శ్రీ రామచంద్రాయ నమ మనం ఈరోజు పన్నెండవ సర్గలోని అరవై ఒకటి నుంచి నూట పదిహేను శ్లోకాల వరకు ఉన్న అర్థాన్ని తెలుసుకుందాం కైకేయి ఎంతకు పట్టు విడవకపోవడంతో దశరథుడు శ్రీరాముణ్ణి కాదని భరతుడు రాజ్యాధికారాన్ని ఎత్తి పరిస్థితులను అంగీకరించడు నిజానికి భరతుడు రాముణ్ణి మించిన ధర్మపరాయణి నేను అనుకుంటున్నాను నేను నీకు ఇచ్చిన మాటను చెల్లించిన ఈరోజు సభలో అందరి ఎదుట నేను ఇచ్చిన మాటను తప్పిన వాడినే అవుతాను కదా కౌసల్య నీతి శాస్త్రంలో చెప్పినట్లుగా ఉత్తమ భార్యగా నాతో నడుచుకుంటోంది రాముడు ఏం తప్పు చేశాడని అడవులకు పంపుతున్నారని కౌశల్య నన్ను అడిగితే నేను ఆమెకు ఏ సమాధానం చెప్పగలను రాముడు నిష్కల్మ హృదయుడు అతడు రామా నీవు అడవులకు వెళ్ళు అని నేను చెప్పగానే అందుకు వెంటనే అంగీకరించి వెళ్ళిపోతాడు తప్ప నాకు అతను ఎదురు చెప్పడు అతడు ఒకవేళ నేను వెళ్ళను అని నాకు ఎదురు చెప్పినా బాగుండేది నాకు కానీ రాముడు అటువంటి వాడు కాదు కదా అతడు అడవులకు వెళ్ళగానే నేను మరణించడం అనేది తథ్యం అప్పుడు నీవు భరతుడు ఈ రాజ్యాన్ని ఏలుకోండి ఒకవేళ రామవనవాసం భరతునికి కనుక ఇష్టమైతే అతడు నా ఉత్తర క్రియలు జరిపించడానికి కూడా నరవుడే అని చెప్పి దశరథుడు కైకేయిని నీవు నా మృత్యుదేవతవు అని చెప్పేసి నిందించడం జరిగింది తర్వాత అతడు మళ్ళా నీ కాళ్ళు పట్టుకుంటాను నాకు మాత్రం నువ్వు కీడు తలపెట్టకు కైకేయి నాపై కనికరం చూపించు అని చెప్పేసి ఆమె కాళ్ళు పట్టుకోవడం కోసమని నమస్కరించడం కోసమని ఆవిడ మీద ఇలా వారితే వెంటనే కైక తన రెండు కాళ్లను వెనక్కి తీసుకుంది దాంతో ఈ దశరథ మహారాజు నేల మీద పడిపోయాడు ఇప్పుడు ఈ యాభై ఐదు శ్లోకాలను ఇప్పుడు మనం పారాయణ చేద్దాం శ్రీమద్ రామాయణే అయోధ్య కాండే ద్వాదశ సర్గహ कैकेयीनिवर्तनप्रयासः नृशंसे पापसङ्कल्पे क्षुद्रे दुष्कृतकारिणि किन्नु दुःखमलीकं वा मयि रामे च पश्यसि न कथं चिद्रुते रामात् भरतो राज्यमावसेत् रामादपि हितं मन्ये धर्मतो बलवत्तरं कथं द्रक्ष्यामि रामस्य वनं गच्छेति भाषिते मुखवर्णं विवर्णन्तं यथै तां हि मे सुकृतां बुद्धिं सुहृद्भिः सह निश्चितां कथं द्रक्ष्याम्यपावृत्तां परैरिवहतां चमूम् मुं किं वक्ष्यन्ति राजानो नानादिग्भ्यः समागताः बालो बताय चिरं राज्यमकारयत् यदा तु बहवो वृद्धा गुणवन्तो बहुश्रुताः परिप्रक्ष्यन्ति काकुत्स्थं वक्ष्यामि किमहं तदा कैकेय्या क्लिश्यमानेन रामः प्रव्राजितो मया यदि सत्यं ब्रवीम्येतत् तद सत्यं भविष्यति किं मां वक्ष्यति कौसल्या राघवेव नमास्थिते किं चैनां प्रतिवक्ष्यामि कृत्वा विप्रियमीदृशं यदा यदा हि कौसल्या दासीवच्च सुखीवच भार्यावद्भगिनीवच्च मातृवच्चोपतिष्ठति सततं प्रियकामा मे प्रियपुत्रा प्रियं वदा न मया सत्कृता देवी सत्कारार्हा कृते तव इदानीं तत्तपतिमां यन्मया सुकृतं त्वयि अपथ्यव्यञ्जनोपेतं भुक्तमन्नमिवातुरं विप्रकारञ्च रामस्य सम्प्रयाणं वनस्य च सुमित्रा प्रेक्ष्य वैभीता कथं मे विश्वसिष्यति कृपणं बत वैदेही श्रोष्यति द्वयमप्रियं मां च पञ्चत्वमापन्नं रामञ्च वनमाश्रितं वैदेही बत मे प्राणान् शोचन्ती क्षपयिष्यति हीनाहिमवतः पार्श्वे किन्नरेणेव किन्नरी न हि राममहं दृष्ट्वा प्रविशन्तं महावने चिरञ्जीवितुमाशंसे रुदन्तीं चापि मैथिलीं सा नूनं विधवा राज्यं सपुत्राकारयिष्यसि नहि प्रव्राजिते रामे देवि जीवितुमुत्सहे सतीं त्वामहमत्यन्तं व्यवस्याम्य सतीं सतीं रूपिणीं विषसंयुक्तां पीत्वे नरहा नरः अनृतैर्बहुमां सान्त्वैः सान्त्वयन्ति स्म भाषसे गीतशब्देन संरुध्य लुब्धो मृगमिवावधीः अनार्य इति मामार्याः पुत्रविक्रायिकं ध्रुवं धिक्करिष्यन्ति रथ्यासु सुरापं ब्राह्मणं यथा अहो दुःखम् अहो कृच्छ्रं यत्र वाचः क्षमे तव दुःखमेवंविधं प्राप्तं पुरा कृतमिवाशुभं चिरं खलु मया पापे त्वं पापेनाभिरक्षिता अज्ञानादुपसम्पन्ना रज्जुरुद्बन्धिनी यथा रममाणस्त्वया सार्थं मृत्युं त्वां नाभिलक्षये बालो रहसि हस्तेन कृष्णसर्पमिवास्पृशं मया ह्यपितृकः पुत्रः समःत्माधुरात्मना तं तु मां जीवलोकोऽयं नौनम् आक्रोष्टुमर्हति बालिशो राजा दशरथो भृशं यः स्त्रीकृते प्रियं पुत्रं वनं प्रस्थापयिष्यति व्रतैश्च ब्रह्मचर्यैश्च गुरुभिश्चोपकर्षितः भोगकाले महत्कृच्छ्रं पुनरेव प्रपत्स्यते नालं द्वितीयं वचनं पुत्रो मां प्रतिभाषितुं सवनं प्रव्रजेत्युक्तो बाढमित्येव वक्ष्यति यदि मे राघवः कुर्यात् वनं गच्छेति चोदितः प्रतिकूलं प्रियं मे स्यात् न तु वत्सः करिष्यति शुद्धभावो हि भावं मे न तु ज्ञास्यति राघवः सवनं प्रव्रजेत्युक्तो बाढमित्येव वक्ष्यति राघवे हि वनं प्राप्ते सर्वलोकस्य धिक्कृतं मृत्युरक्षमणीयं मां नयिष्यति यमक्षयं मृते मयि गते रामे वनं मनुजपुङ्गवे इष्टे मम जने शेषे किं पापं प्रतिपत्स्यसे कौसल्यां मां च रामं च पुत्रौ च यदिहास्यति दुःखान्यसहति देवी मामे वानुमरिष्यति कौसल्यांच सुमित्रांच मांंच पुत्रै स्त्रीभिः प्रक्षिप्य नरके सात्वं कैकेय सुखेता भव मया रामेण चत्यक्तं शाश्वतम सक्तृतम गुणैः ईक्ष्वाकुकुल मक्षोभ्यं आकुलं पालयष्यसि प्रियं चे धरतस्यैतत भवेत् मास्म मे भरतः प्रयतकृत्यं गतायुषः अहन्ता नार्ये ममा मित्रे सकामा भवकैकयि मृते मयि गते रामे वनं पुरुषपुङ्गवे सेदानीं विधवा राज्यं सपुत्राकारयिष्यसि त्वं राजपुत्री वेदेन न्यवसो मम वेश्मनि लोके ध्रुव परिभव मे सर्वूतेषु चा यपकृतस्ता कथम रथर्विभुर्या गज मुहुर्मुहु रामो महारण्ये वत्सो मे विचरष्यति सोदाह सोदाहकुंडलधारिण अहम पूर्वा पचंतिस्मा स्म प्रशस्त पान भोजनम सकथन्नु नु तिक्ता निकटुका कटुका चयन व्यहारम सुत मे वर्त महावस्त्र संवीतों भूत्वा काषाय परिधानस्तु कथं भूमौ निवत्स्य कस्यैतद्दारुणं वाक्यम् एवं विधमचिन्तितं वे रामस्यारण्यगमनं भरतस्याभिषेचनं धिगस्तु योषितो नाम शठाः स्वार्थपराः सदा नब्रवीमि स्त्रियः सर्वा भरतस्यैव मातरम् अनर्धभावेऽर्धपरेऽनुशंसे ममानुतापाय निविष्टभावे किमप्रियं पश्यसि मन्निमित्तं हितानुकारिण्यथवापि रामे परित्यजेयुः पितरो हि पुत्रान् भार्याः पतिंश्चापि कृतानुरागाः कृत्स्नं हि सर्वं कुपितं जगत्स्यात् दृष्ट्वैव रामं यसने निमग्नम् अहं पुनर्देवकुमाररूपम् अलङ्कृतं तं स्वतमाव्रजन्तम् नन्दामि पश्यन्नपि दर्शनेन भवामि दृष्ट्वा च पुणर्युवे विनापि सूर्येण प्रवृत्तिः अवर्षता वज्रधरेण वापि रामन्तु गच्छन्तमितः समीक्ष्य जीवन्न कश्चित्विति चेतना मे विनाशकामाम् अहिताममित्राम् आवासयं मृत्युमिवात्मनस्त्वाम् चिरं धृतासि सर्पी महाविषातेन हतोस्मि मोहात् मया च रामेण च लक्ष्मणेन प्रशास्तु हीनो भरतस्त्वया सह पुरं च राष्ट्रं च निहत्य बान्धवान् ममाहितानां च भवाभिहर्षिणि नृशंसवृत्ते व्यसनप्रहारिणि प्रसह्यवाक्यं यदिहाद्यभाषसे ननामते ना कखात्तंतो विसीर्यमाना दशनाहस्रधा न किंचिदाहा हितम वचो न वेति परुषाण भाषि कथन नुरा ह्यधिरा ह्यभिरामवादि ब्रवीशिदोषागुण नि प्रताम्यवा प्रज्वल प्रणश्यवा सहस्रसो वा स्फुटितामहीं व्रजा न ते करिष्यामि वचः सुदारुणं ममाहितं केकयराजपांसनी। क्षुरोपमां नित्यमसत्प्रियं वदां प्रदुष्टभावां स्वकुलोपघातिनीं न जीवितुं त्वां विषहे मनोरमां द्यधक्षमाणां हृदयं सबन्धनम् न जीवित मेस्ति पुनः कुत सुखम विनात्मजेनात्मत कुकु देवी न कर्हसी स्पृशा पादावपिते ते प्रसीद मे सभूमिपालों विलपन्ननाथवत् हृदय तो मात्रया उभाव संस्पृश्य यथास्तथाशे श्रीमद्रायण वाल्मीक आदि आदिकाव्ये अयोध्या द्वादशसर्ग